तत् श्रीलक्ष्मीसहस्रम् आरम्भस्तभकः लक्ष्मीचरणराजीवलाक्षालक्षितवक्षसे विश्वसर्गादिलीलाय वेङ्कटब्रह्मणे नमः लक्ष्मीचरणराजीवलाक्षालक्षितवक्षसे विश्वसर्गादिलीलाय वेङ्कटब्रह्मणे नमः असदृशमरुणाब्जदृशं प्रस्मिन्नपयोदरस्फुरन्मूर्तिं मनसि दधीमहि सततं मातारं मातरं च लोकानां प्रातरम्बुजविडम्बिलोचनां मातरं त्रिजगतामुपास्महे शीतरं य करुणावलोकनैर्यातरं गयति मङ्गलानिनः आचक्रायुधमाचमामकगुरोर् आचार्यवर्गं भजे मध्यस्तैरिगनाथयामुनमुखैर्माञ्जैषनातीकृतम् क्षीराम्बोधिसुता पयोदरपयः पुरायि वोधित्वरा यद्वाचां विसरा जगन्ति नितराम् उज्जीवयन्ति स्वयं जलति दुखितुस्तुत्या सत्या सती मम भारती रचयतु नमो वाचे प्राचेतसानन जन्मने भवधवभय भवं तापं लोपं नयन्त्य नयन्त्यनया भुवि सुलभतां नीता सीताचरित्रसुधाझरीः पराशरमुनीषितुः प्रणतिकर्म कुर्मस्तराम् अहीनघुनशोभितैर् अमृतसाधनोत्कण्ठिभिः यधियकृतिसिन्धूनां विमतितेन यत्नाद्बुधैः प्रकाशमिह नीयते परमपूरुषप्रेयसी ददाद्दद्यकुदृष्टिस्सर्पगरुडत्रय्यन्तविद्यागुरुः श्रीमान्वेङ्कटनाथदेशिकमणिः श्रेयांसि भूयांसि मे लवेन दत्सेृष्टिल भजता याभुव रमे तेन विभुता सुषु प्रतिष्ठाता शीतज्योतिषिखरी नगरी सागरांबोधराध राधे जल्पम जल्पम, जल्पम जल जनिलये अन्तमित्यासमृद्धिं निर्भिण्णामेन भगवती भारतीयं त्वदीयं स्तोत्रं चित्रं स्फुरति जननी स्वैरमारब्धुकामां मदान्तक्षेणीपथ्यसपसदमनः प्रीणनकृते नमस्कारं भ्रूमो भगवति चमत्कारवचसे विधात्रीमानन्दं विपुलमिगचामुत्र च तव स्तुतिं प्रस्तौ त्वं हो भरणिरसनायाध्यरसना तत्तादृग्रशना विदग्धरसना कण्डूतिनिर्धूतये केचिन्नीचविचारगोचरगिरो ग्रत्नन्तुमित्याकृतीः स्वम्भाब्रह्मपुराणजिग्जिग्मजिग्मगशगशिरकम्पावहं पावनी कर्तुं देवि वयं पुनस्तवकता रम्भाय गृम्भामहे शय्याशब्दगणानुशासनचना चन्दोमयं वाहनं सोदर्यस्तु कलानिधिस्तवर मे सोनुश्च भानीपतिः तस्यास्ते पुरदस्तवमिथ मतिः प्रोजृम्भितं श्रावयन् गुञ्जाविक्रयिणश्रयामि पदवीं माणिक्यपुञ्जा पुञ्जापणे कवीनां प्रत्नानां कबलितसुधास्वादिममै मदेैः अनूचानैस्तोत्रैः श्रुतिजडिमभाजो जननिते अजामित्वायैव स्तवमिममकुपारतनये वियाता ग्रत्नीमो विहसनपदैः कैरपिपधैः विद्वद्भ्य स्वधमानयात्मकृतया विश्वाम्बनाधीयते स्तुत्या ते सुखमज्ञचेतसिदृशत्प्रायेण धूये ततः गान्धर्वी हि पुरन्दरादिशिरसा मान्दोलयित्री चिरं गीतिः सा बधिरान्न नन्दयति चेत् किं चिन्नमेतावता वक्तुं नैव चतुर्विधा श्रुतिरसा वीष्टेन चाष्टश्रुतिः नो चक्षुः श्रुतिरप्यहो तव गुणान् नारायणप्रेयसी स्तोतुं त्वामपि तामहं व्यवसितो दूरं हनुमन्मुखैः दुर्लङ्घ्यं जलधिं तरितुमनसः पङ्गोर्धदे चापलम् गर्वदुर्वसुधापतिस्तुतिवरव्याहारकूपान्धतः निर्विण्णाशय एष वेङ्कटकविः पङ्केरुहावासिनी अद्यत्वद्गुणवर्णनामृतरसैर् आनन्दितुं जृम्भते चिञ्चापर्णरसा वसन्नरसनः पुङ्ग्रेक्ष् पुण्ड्रेक्षुसारैरिव नाहं जाने न वरसगतीर्नाथमुक्षुन् न मन्यैः नालङ्कारानपि न च वचो स्तोतुं मातस्तदपि भवतीं त्यक्तलज्जो यतेहं मन्तुं किं तु प्रदितकरुणा चन्तुमर्हस्य मुं त्वं चक्षुस्मन्तश्चरणकमले चक्षुषा श्रोत्रवन्तः श्रोत्रे भूमेर्जलधितनये जन्मवन्तोऽपि न स्मः वक्त्रान् या सन् भगवति न षट् पंचच्वारी वान तस्मास्मा असतु जन स्तोष्यतस्वुनौम अभूमिस्वूमा जननी जरती नाम घिरा असो कस्मादृकृशन जन मनीषोक्तिषय अशक्यानामोर्वाग्निरपी निफीत निधिमपाम् अपारं तं पातुं मशकशिशुकः किं प्रभवति परमितरकाले विधिमुकां वयं मातस्ते वा तव नुतिदशायां समधियः निकर्षोत्कर्षौस्तां निशितु शशिकद्योतमहसोः दिवाको वा भेदो दिनकरकरव्रातजटिले वाग्भिक्कोरखितानि ते स्तोत्राणि वाणीपते अस्माकं सुमितां स्तुतिं कलयताम् अभ्यम्बतुल्यं पलं कौभेरीं श्रियमानशे बहुतरैः कश्चित् कश्चित्तपोभिश्चिरात् येनामाशु कुछे लिए व जग्रगे दाना प्रधाना धपी आसन दंय दमा गुणांश बहून आस्वाद्य शक्राधयो ग्रहनं तोपी गुणार नवां सुमनसो वित्रांस चकोराकणान् एनाङ्कादविशेषमार्तिशमनं तत्रोभयेषामपि देवि श्रीवृषशैलदेवधयिते दाक्षिण्यपञक्षिते मातः साहसतस्तवस्तवमिमं कर्तुं प्रवृत्तस्य मे उन्मीलन्तु परं गिरस्तव करा लङ्कारपङ्केरुहात् प्रेङ्कतुङ्गषडङ्ग्रिसङ्गविसरज्झङ्कारशङ्काकृतः पध्यानां दशर्भियधस्तुतशतैस्त्वत्प्रेयसपादुकां त्रैह्यन्तार्यकविपरोहयमुकस्तत्राम्ब को विस्मयहा स्तोकप्रज्ञमतीव मूकमपि मां श्लोकैः सहस्रेणते स्तोतारं सूक्ष्ममतिभिः कस्मान्न विस्मीयते मन्ये सत्स्वमपि वाङ्मयेषु विदुषा मन्येषु धन्यैर्बुधैः उक्तिर्मे भुवि देवि भद्रे त्वद्रमणप्रशस्तचरणद्वन्द्वैकसंसर्गतो वर्गस्वर्गधुनीं बिभर्तिशिरसा भूह्यः सुस्वम्भुषुः तव स्तोत्रे मन्दाः कति जिदति चित्रेऽपि कमले न विन्दन्त्यानन्दं यदि तदपि न नम्लायति मनः स्तुजे देवस्रष्टा सखिलविपुलेऽस्मिन् क्षितितले चमत्कारानन्धानुभवचतुरान् द्वित्रिचतुरान् सुचारु मधुमोचिकारसमुचो वचो देवता कचामृतकचाकचि प्रचुरचातुरीमे दुराः नरासतमिन्दिरा कुणकथासुधा दोहिणीः उपाध्वमिह वेङ्कटाध्वरिकवेरुधारा गिराः स्वैरं प्ररोहयतु पद्यसहस्रमाशु दासस्य मे वदनसीं नितभावलोकः यक्वापि हन्त सकृधञ्जलि जन्तो सौति सहस्रमक्षन् सहस्रमक्ष्णाम् पङ्कजनिलये स्तोत्रं वेङ्कटकविघीतमेतदविगीतं किङ्करकृतमिति कृपया त्वं कलयितुमर्घसि प्रसीदन्ति पङ्कजनिलये स्तोत्रम् वेङ्कटकविगीतमेतदविघीतं किङ्कर कृतमिति कृपया त्वं कलयितुमर्घसि प्रसीदन्ती रसिकालिभिरास्वाद्यं रम्यं श्रीकरविलसदलङ्क लङ्करणं विकसतु सूर्य सूर्यालोकात् सूर्या पद्यसहष्ट्रं सहष्ट्रपत्रमिव रसिकालिबिरास्वाध्यम रम्यम श्रीकर विलसदलंकरण विकसत सूर्यालोकात् पद्य सगस्तम सगस्त्र पत्रमिव इति श्रीमद् वेंकटाद्भ विरचिते श्रीलक्ष्मी लक्ष्मी सहस्रे आरंभस्तबकः